नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय शर्वाय रुद्राय वरदाय च
भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने नमो भवाय सर्वाय रुद्राय वरदाय च भवसूनां पते नित्यमुग्राय च खपर्दिने